श्रीमहामृत्युञ्जय रक्षास्तोत्रम्। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। सतावर्त प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्म मृत्युजरारोगै पीडितं कर्मबन्धनैः। तावकस्त्वगतः प्राणश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यं मनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां
नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। सतावर्त प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्म मृत्युजरारोगै पीडितं कर्मबन्धनैः। तावकस्त्वगतः प्राणश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यं मनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। सतावर्त प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्म मृत्युजरारोगै पीडितं कर्मबन्धनैः। तावकस्त्वगतः प्राणश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यं मनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने
प्रणतः क्लेशनाशाय योगिनां पतये नमः। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्योगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। सतावर्त प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्म मृत्युजरारोगै पीडितं कर्मबन्धनैः। तावकस्त्वगतः प्राणश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यं मनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं
यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। सतावर्त प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्म मृत्युजरारोगै पीडितं कर्मबन्धनैः। तावकस्त्वगतः प्राणश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यं मनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। सतावर्त प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्म मृत्युजरारोगै पीडितं कर्मबन्धनैः। तावकस्त्वगतः प्राणश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यं मनुं जपेत्। नमः शिवाय साम्बाय
हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। सतावर्त प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्म मृत्युजरारोगै पीडितं कर्मबन्धनैः। तावकस्त्वगतः प्राणश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यं मनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति।
कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् सतावर्त प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्म मृत्युजरारोगै पीडितं कर्मबन्धनैः तावकस्त्वगतः प्राणश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यं मनुं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् सतावर्त प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्म मृत्युजरारोगै पीडितं कर्मबन्धनैः तावकस्त्वगतः प्राणश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यं मनुं जपेत्
नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् सतावर्त प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्म मृत्यु जरारोगै पीडितं कर्मबन्धनैः तावकस्त्वगतः प्राणश्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यं मनुं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारणं नमामि शिरसा देवं
किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्योगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। सतावर्त प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्म मृत्युजरारोगै पीडितं कर्मबन्धनैः। तावकस्त्वगतः प्राणश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यं मनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतः क्लेशनाशाय योगिनां पतये नमः। श्रीमार्कण्डेयपुराणे मार्कण्डेयकृतं महामृत्युञ्जयरक्षास्तोत्रं श्रीशिवार्पणमस्तु। ॐ शिवाय नमः।